नमो भगवते रुद्राय नमस्ते रुद्रमण्यव उतोत नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः शिवतमा बभूवते धनुः शिवा शरव्यायातवर्तया नो रुद्रमृडया या ते रुद्र शिवा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभि चाकशीः यामिशु गिरिशन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्र तान् कुरु मा हिज्ञ पुरुषं जगथा शिवेन वचसात्त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिजगदयक्ष्मगं सुमना असथा अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिषका अहिगश्च कञ्चया तु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चे रुद्रा अभितो दिक्षु श्रीता सहस्रशो लवै शाकं इमहे असौ यो लवो सर्पति नीलग्रीवो विलोहितः उतैनन् गोपा अदृशन्नदृशन् मुदहार्यः उतैनन् भूतानि स दृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मधः तो ये अस्य सत्वानु लहन्ते भ्यो लकरन नमः प्रमुंच धन्वनस्त्व मुभयो रात्नी और जामा याश्चते हस्तै शवह पराता भगवो वपा भुवतत्य धनुस्तकं सहस्राक्षशके शुधे निशीर शल्याना मुखाशिवो नः सुमना भव कपर्दिनो विशल्यो बाणवागन्वता अनेशन्न शेशव आभुरस्य निषङ्गतिः या ते हेतिर्नी बभूव ते तया अस्मान् विश्वतस्त्वमयक्ष्मया अरिभुज नमस्ते अस्त्वायुधायानातताय वा उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वथम् अथो यशुधिस्तवारे अस्मन्निधेहि तं श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुशाय दिव्याधिमे अन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविमे क्षेत्राणां पतये नमो नमःताया हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नमो नमोच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमो। नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमो। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय सुप्स्तेनानां पतये नमो नमो शुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये नमो नमो निचेरवे रवे परिचरायारण्यानां पतये नमो नमःस्रकाविभ्यो जिघागुसद्भ्यो मुष्णतां पतये नमो नमसिमद्भ्यो नक्तञ्चरद्भ्य प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमद्भ्यो धनवादिभ्यश्च वो नमो नमातङ्गवानेभ्यः प्रतिदानेभ्यश्च वो नमो नमायच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो नम दस्यद्भ्यो विद्यभ्यश्च वो नमो नमासीनेभ्य शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो लश्वपतिभ्यश्च वो नमः